धृतराष्ट्रौवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकाः पाण्डवाश्चैव किम कुर्वत सञ्जया सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकम् न्यूनं दुर्योरनस्तदा आचार्यमुपसंगम्य राजावचनमब्रवीत पश्यैदां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं म्यूढां द्रुपदपुत्रेण <laughs> तव शिष्येण धीमताम् अत्र सूरामयेश्वासाः भीमार्जुनसमायुधि नियुधानो विराटश्च ध्रुपदश्च महारतः

जीविताः नानाशस्त्रप्रहरणान् सर्वे युद्धविशारदाः अपर्याप्तम् तदस्माकं बलं भीष्माभि रक्षितम् पर्याप्तं वलं भीष्माभि रक्षितम् धन्यवादः धन्यवादः हरे कृष्ण